नृताण्डव ॐ नमो नारायणाय नन्दनन्दनदेववन्दनपापि नंद पावनकारितं कंसनाशनमल्लमर्दनकालिनागप्रसारितं कामजातकघातनारककारककृतकारितं हे रमापतिभार्गवीपतित्राहि मां भवसागरम् गोपीमोहनधेनुदोहनकारकीगणसेवितं नारकीगणपावनी व्रजमोहनरूपधारितं वस् रक्षण स्वस्य मोक्षणधारणाधृतधारितं हे रमापतिभार्गवीपति त्राहि मां भवसागरं रक्षनाशकदक्षगर्वितगञ्जितभयदायकम् नायिकाकुलशायकमूलकालपालकदायकं भक्तपालनदुष्टनाशनकारणकृतशायकम् कृतशायकं हे रमापतिभार्गवीपति त्राहि मां भवसागरं तारिवारणकारिकारणमारणागणनाशितं शक्रगञ्जन धेनुपालक लोक रक्षक धर्मस्थापक कारितम् हेरमापति भार्गवीपति त्राहिमं भव सागरम् शैव गाणपशौरवैष्णवशक्तिचक्रविहारितं देववैदिक मुक्ति दायक धारितं धर्म अर्थक कामस्वार्थक अर्थमनर्थ निवारितम् हे रमापति भार्गवीपति त्राहि मां भवसागरम् रूपभास्कर इन्दुनिशाकर तापत्रय इन्दुनिशाकरतापत्रयनिवारितं पापशोधक ज्ञानरोधक बुद्धबोधक बुद्धबोधककारितं भद्ररक्षक कर्ममूलक कर्ममूलकछेदककृतदायकं हे रमापति भार्गवीपति त्राहि मां भवसागरम् तमातरगोत्रघातरपात्रपातरसुन्दरं गोपवाशवघातवाशवदायकधृतमन्दरं वासहारिण पासधारिणतारणकृतमन्दरं हे रमापतिभार्गवीपतित्राहिमां भवसागरं हे दयार्नवत्राहिमानवजन्म प्राभवनाशनम् हे माधर कारक माधरकारकस्वरभूषकं हे हरिजनपालकघनवर्षधारणसाधकं हे रमापति रमापतिभार्गविपति त्राहिमं भवसागरं त्राहिमं भवसागरं त्राहिमं भवसागरम् इति चक्रधरिणाशु भार्गविपतितोषणम् यः पठेत् प्रातः उत्थाय शृणुयात् वा समाहितं गवां कोटिप्रदानत्वं फलं प्राप्नोति मानवः अध्यात्मभावयो यस्तु सद्यो मुक्तिर्भविष्यति इति विष्णुतण्डवः सम्पूर्णम्